ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। श्रीमात्रे नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। आपमापमपः सर्वाः। अस्मादस्मादितो मुतः। अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धिया। वायुवस्वारश्मिपतयः। मरीच्यात्मानो अद्रुहः। देवीर्भुवनसुवरीः। पुत्रवत्वाय मे सुता। महानाम्नीर्महामानाः। महसो महसस्वः। देवे पर्जन्यसुवरीः। पुत्रवत्वाय मे सुता। अपासुष्णिमपारक्षः। अपास्नुष्णिमपारघम्। अपा आघ्रामपचावर्तिम्। अपदेवीरितो हिता। वज्रं देवीरजितागुश्च। भुवनं देवसुवरीः। आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशथ। शिवानः सन्तमा भवन्तु। दिव्या आपवोषधयः। सुमृडीका सरस्वती। माते व्योमसन्दृशी। स्मृतिप्रत्यक्षमैतिह्यम्। अनुमानश्चतुष्टयम्। एतैरादित्यमण्डलं सर्वैरेव विधास्यते। सूर्यो मरीचिमाधत्ते। सर्वस्माद्भुवनादधि। तस्यापाकविशेषेण स्मृतं कालविशेषणं। न देव प्रभवात् काचित्। अक्षय्यास्यन्दते यदा। तान्नद्योऽभिसमायन्ति। सोरुः न निवर्तते। एवं नानासमुत्थानाः। कालाः संवत्सरगश्रिताः। अनुशश्च महसश्च सर्वे समवयन्त्रितं। सतैः सर्वैः समाविष्टः। ऊरुः सन्न निवर्तते। अधिसंवत्सरं विद्यातु। तदेव लक्षणे। अनुभिश्च महद्भिश्च समारूढप्रदृश्यते। संवत्सरप्रत्यक्षेण नादिसत्त्वप्रदृश्यते। पटरो विक्लितः पिङ्गः। एतद्वरुणलक्षणं। यत्रैतदुपदृश्यते। सहस्रं तत्र नीयते। एकगुंहि शिरोणानामुखे। कृत्स्नं तदृतलक्षणम्। उभयतः सप्तेन्द्रियाणि। जल्पितं त्वेव दिह्यते। शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः। तस्यैषा भवति। शुक्रन्ते अन्यद्यजतन्ते अन्यतु। विषुरूपे अहनेद्यौरिवासि। विश्वायिमाया अवशिस्वधावः। भद्राते पूषन्निहरातिरस्त्विति। नात्र भुवनं न पूषा न पशवः। नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यातु। एतद्वै संवत्सरस्य प्रियतमगुं रूपम्। योऽस्य महानद्द उत्पस्यमानो भवति। इदं पुण्यं कुरुष्वेति तमाहरणं दध्यातु। साकञ्जानागुं सप्तदमाहुरेकजं षडुध्यमा ऋषयो देवजा इति तेषामिष्ठानि विहितानि धामसः स्तात्रे रेजन्ते विकृतानि रूपसः। को नु मर्या अमिदितः सखा सखायमब्रवीतु। जहाको अस्मदीशते यस्तित्याजसखि विदगुं सखायं न तस्य वाच्यपि वागो अस्ति। यदि गुं शृणोत्यलकगुं शृणोति न हि प्रवेद सुकृतस्य पन्दामिति। ऋतुर्ऋतुनानुध्यमानः विननादाभिधावः षष्टिश्चत्रिगुंशकावल्गाः। शुक्लकृष्णौशसास्तिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः। अमुनाधयतेत्यन्यानु अमोगुश्च परिरक्षतः। एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयातु। प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः। ऋतूनान्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेणावर्तते सः। निजहन् पृथिवीगुं सर्वां ज्योतिषा आप्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधत। संवत्सरीणं कर्मफलं वरुषाभिर्ददतागुं सह अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते। शीतेन आव्यदयन्निव रुरुदक्ष इव दृश्यते। ह्लादयते ज्वलतश्चैव स्याम्यतश्चास्य चक्षुषे। या वै प्रजा भृगुष्यन्ते संवत्सरात्ता भृगुष्यन्ते। याः प्रतितिष्ठन्ते संवत्सरेता प्रतितिष्ठन्ते वर्षाभ्य इत्यर्थः। अक्षिदुःखोऽत्यतस्यैव विप्रसन्ने खनीनिके आङ्क्ते चाध्यनन्नास्ति। ऋभूणान्तन्निबोधत कनकाबानिवासागुंसि अहतानि निबोधत। अन्नमसृणीतमृज्मीत अहं वो जीवनप्रदः। एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते। अभिधोन्वन्तो विघ्नन्त इव वातवन्तो मरुद्गणाः। अमुतो जेतुमिषुमिखमिव सन्नद्धाः सह ददृशेह। अपद्वस्तैर्वस्तिवर्णैरिव विशिखाशक्कबर्धिनः। अक्रुद्धस्य योऽस्यमानस्य क्रुद्धस्येव लोहिनी। हेमतच्चक्षुषे विद्यातु अक्ष्णयोः क्षुपणोरिव अक्ष्णयोः क्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे। एतावाच प्रवदन्ति वैद्युतो यान्ति शैशिरीः। ता अग्निपवमाना अन्वैक्षत। यः जीविकामपरिपश्यन्नु तस्यैषा भवति। इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्म सप्रदा आवृणे। अतिताम्राणि वासागुंसि अस्थिवज्ञिशतग्नि च विश्वे देवा विप्रहरन्ति। अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृखच्च न विद्यते। दिव्यस्यैकादनुरात्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ध्यामसि न स्वयं। तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते। एतदेव शय्योर्बार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरात्रिः शिरवुत्पिपेष सप्रवर्घ्यो भवतु। तस्माद्यः सप्रवर्घ्येन यज्ञेन यजते रुद्रस्य सशिरप्रतिदधाति। नैनगुं रुद्र आरुको भवति य एवं वेद। अत्योर्ध्वाक्षोतिरश्चातु शिशिरप्रदृश्यते नैव रूपं न वासागुंसि न चक्षुः प्रतिदृश्यते। अन्योन्यन्तु नैगस्रातः सतस्तद्देव लक्षणम्। लोहितोक्षिशार्शीर्ष्णिः सूर्यस्योदयनं प्रति त्वं करोषि न्यञ्जलिकां त्वं करोषि निजानुकां निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिति तस्मै सर्वर्तवो नमन्ते मर्यादाकरत्वात् प्रपुरोधां ब्राह्मण आप्नोति य एवं वेद सकलु संवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुं सुमतीमतिष्ठतु इयान कृष्णो दशभिः सहस्रैः आवर्तमिन्द्रः सच्याधमन्तम् उपस्नुहितं रुमणामदद्रामिति एतयैवेन्द्रः सलावृक्ष्या सह असुरान् परिवृश्यति पृथिव्यगुं सुमतीं तामन्ववस्थितः संवत्सरो दिवञ्च नैनं विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति प्रस्यते स्वर्गालोकात् युत्ऋतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अधवोर्ध्वगुंसनिर्वचनाः आरोगो भ्राजपटरपतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अणपस्फुरन्त इति कश्यपोष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्पं कस्य परोचनावतु इन्द्रियावत् पुष्कलं चित्रभानुं यस्मिन् सूर्या अर्पिताः सप्तसाकं तस्मिन् राजानमिति विश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधि निर्धमति भ्रस्ता कर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्या प्राणाः सूर्या इत्याचार्याः अपश्यमहमेदान् सप्तसूर्यानिति पञ्चकर्णो वास्यायनः सप्तकर्णश्च प्लाक्षिः अनुस्रविक एव नौ कश्यप इति उभौ वेदयिते न हि सेकुमिव महामेरुं गन्तुम् अपश्यमहमेतः सूर्यमण्डलं परिवर्तमानं गार्ह्यप्राणत्रातः गच्छन्तमहामेरुम् एकञ्चाजहतं भ्राजपटरपतङ्गानिहने तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पतिर्दक्षिणावाणु ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तद्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नानासूर्याः सप्तहोताररुद्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राजऋतून् करोति एतयैवावृता सहस्रसूर्यताया इति वैशम्पायनः तस्यैषा भवति यद्ध्यावयन्द्रते शतगुं शतं भूमिः उत स्युः नत्वा वज्रन् सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादृतूनां नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्टातवोर्ध्वं तेषामेषा भवति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्तस्तु सश्चेति वेदमभ्रन्निविशते क्वायगुं संवत्सरोमिदः क्वाहक्वेयं देवरात्रीं क्व मासा ऋतवश्रिताः अर्धमासा मुहूर्ताः निमेषास्तुष्टिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्ति सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यपप्रपद्यन्ते विद्युत्सूर्ये समाहिताम् अनवर्णे इमे भूमिम् इयञ्चासौ सरोधसीं यज्ञस्वितत्रान्तराभूतं येने मे विदृते उभे। विष्णुना विद्रुते भूमिम् इति वस्यस्य वेधनाम् इरावती धेनुमती हि भूतम् सोऽयवसनी मनुषेदसस्ये व्यष्टभ्नाद्रोदसी विष्णवेते दादर्दपृथिवीमभितो मयूखैः। किं तद्विष्णोर्फलमाहुः का दीप्तिः किं परायणम् एको यद्दारयद्देवः रेजति रोदसी उभे। वाताद्विष्णोर्फलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्दारयद्देवः यद्विष्णोरेकमुत्तमम्। अग्नयो वायवश्चैव एतदस्य परायणम् पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं चतुं लोकं च पुण्यपापानाम् एतत् पृच्छामि सम्प्रति। अमुमाहुः परं मृत्युं पवमानं तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते। अनाभोगा परं मृत्युं पापा संयन्ति सर्वदा आभोगास्त्वेव संयन्ति यत्र पुण्यकृतो जनाः। ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः। त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्तासतो गृहाणु कस्यपादिताः सूर्याः पापा निर्घ्नन्ति सर्वदा रोदस्योरन्तर्देशेषु तत्र न्यस्यन्ते वासवैः। ते शरीरा प्रपद्यन्ते यदा पुण्यस्य कर्मणः अपान्यपादकेशासः तत्र ते योनिजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अध्यमानाः स्वकर्मभिः। अशातिकाः कृमय इव ततः पूयन्ते वासवैः। अपैतं मृत्युञ्जयति य एवं वेद स खल्वैवं यद्ब्राह्मणः दीर्घश्रुत्तमो भवति। कस्य पश्यातिथि सिद्धगमनः तस्यैषा भवति। आयस्मिन् सप्तवासवाः रोहन्ति पूर्यारुहः ऋषिर्ह दीर्घश्रुत्तमः इन्द्रस्य घर्मो अधितिरिति कश्यपस्य को भवति। यः सर्वं परिपश्यतीति सौक्ष्म्यातु अदाग्नेरष्टपुरुषस्य तस्यैषा भवति। अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योयोद्यस्मज्जुहुराणमेनः भूयिष्ठान्ते नममुक्तिं विदेमेति। अग्निश्च जातवेदाश्च सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिरादाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्ठौ वसवः क्षिता इति। यदद्वेवाग्नेरश्चिर्वर्णविशेषाः नीलाशिश्च पीतकाश्चिश्चेति अदवायोरेकादश पुरुषस्यैकादश स्त्रीकस्यां प्रभ्राजमाना व्यवदाताः याश्च वासुकि वैद्युताः रजताः परुषा श्यामाः कपिला अतिलोहिताः ऊर्ध्वा अवपतन्ताश्च वैद्युत इत्येकादश। नैनं वैद्युतो हि नस्ति य एवं वेद स होवाच व्यासपाराशर्यः विद्युद्वदमेवाहं मृत्युमयीच्छमिति न त्वकामगुं हन्ति य एवं वेद। अदगन्धर्वगणाः स्वानभ्राट् अङ्गारिर्भम्भारिः अस्तः सुहस्तः कृशानुर्विश्वावसुः मूर्धन्वान् सूर्यवच्चाः कृतिरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्गरो हि नस्ति य एवं वेद। गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अधनिगधव्याख्याताः ताननुक्रमिष्यामः। वराहवस्वतपसः विद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते ये चेमे शिमिविद्विषः पर्जन्याः सप्तपृथिवीमभिवर्षन्ति वृष्टिभिरिति एतयैव विभक्तिविपरीताः। सप्तभिर्वातैरुदीरिताः अमून् लोकानपि वर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्यायन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारम् जमदग्निमकुर्वत जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तुप्तासः ब्रह्मणा वीर्यावता शिवान प्रदिशो दिशः तच्चयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे चञ्चतुष्पदे सोमपा असोमपा इति निगधव्याख्याताः। सहस्रवृदियं भूमिः परं व्योम सहस्रवृतो अश्विना भुज्यूना सत्यां विश्वस्य जगतस्पति जाया भूमिपतिर्व्योमा मिथुनन्ता अतुर्यदुः पुत्रो बृहस्पति रुद्रः सरमा इति स्त्रीपुमं शुक्रं वामन्यद्ययतं वामन्यतो विषुरूपे अहनेध्यौरिवस्तः विश्वाहि माया अवदस्वदावन्तौ भद्रावां पोषणा विहरातिरस्तु वासा आत्यौ चित्रौ जगतौ निदानौ द्यावा भूमि शरदः सगुं सखायौ तावस्विनारासभा आस्वाहवं मे सुबस्पति आगतगुं सूर्यया सह दुग्रोहभुज्युमस्विनोदमेघे रयन्न कश्चिन्ममृवाम् अवाहाः तमोहतर्णौभिरात्मन्वतेभिः अन्तरिक्षप्रभिरबोधकाभिः तिस्रः क्षपस्त्रिरः दिव्रजद्भिः नासत्यावुज्जुमोहतु पतङ्गैः समुद्रस्य दन्वन्नार्द्रस्य पारे त्रिवीरदैः शतपद्भिः सवितारं वितन्वन्तम् अणुबध्नाति साम्बरः आपपूरुषम्भरश्चैव सवितारे पशो भवतु त्यगुं सुतुप्तं विदित्वैव बहुसोमगिरं वसीम् अन्वेतुग्रोवक्रियान्तम् आयसूयान् सोमतृप्सुषु ससङ्ग्रामस्तमोऽध्योत्योतः वाचोघापिपाति ततु सतद्गोविस्तवा आत्येत्यन्ये रक्षसानन्विताश्चये अन्वेति परिवृत्यास्तः एवमेतौस्तो अश्विनां ते एतेध्युप्रदुयोः अहरहर्गर्भं दधारे तयोरेतौ वस्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ अग्निश्चादित्यश्च रात्रेर्वत्सः श्वेत आदित्यः अन्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ पुत्रश्च वैद्युतश्च अग्नेर्पुत्रः वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वत्सौ उष्मा च नीहारश्च वृत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रि गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्बणं यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या उल्बणम् एवमेतस्या उल्बणं प्रजयिष्णु प्रजया च पशुभिश्च भवति य एवं वेद एतमुद्यन्तमपि यन्तं चेति आदित्यपुण्यस्य वत्सः अथ पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषा आं प्रत्नु अभिरक्षति व्रतं महःसमुद्रं वरुणस्तिरोधते धीरा इच्छे कुरुद्धनुरेष्वारभम् पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतदामो अश्नुते श्रुता स यद्वहन्तस्तः समासत ब्रह्मादेवानाम्। असतः सद्येत तक्षुः ऋषयः सप्त्रात्रिश्च यतु सर्वे त्रयो अगस्त्यश्च नक्षत्रैः संकृतो वसन्नु अधसवितस्यावास्वस्यावर्तिकामस्य अमीयरुक्षाणि हता स उच्च नक्तं ददुषे गृहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विशिखाशच्चन्द्रमा नक्षत्रमेति तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। तस्य वितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरं भगस्य धीमहि अपागोहत सवितातृभीणुं सर्वान् दिवो अन्धसः नक्तन्तान्यपवन्दृशे अस्त्वस्ना सम्भविष्यामः नाम नामैव नाम मे न पुगुंसगं पुमाग्यस्त्र्यस्मि स्थावरोऽस्म्यदजङ्गमः यजेयक्षियष्टाहे च मया भूतान्ययक्षत वसवो मम भूतानि अनुबन्द्योऽस्म्यहं विभुः स्त्रियः सतीः तावु मे पुगुंस आहुः पश्य दक्षान्वान्न विचेतदन्दः कविर्यः पुत्रः स इमाचिकेता यस्ताभिजानात् सवितुः सतु यस्ताभिजानात् सवितुः पिता सतु अन्धो मणिमविन्धतु तमनङ्गुलिरावयतु अग्रीवः प्रत्यमुञ्चतु तमजिह्वा असश्चताम् ऊर्ध्वमूलवाक्चाकं वृक्षय्यो वेद सम्प्रति न स जातु जनः सद्दध्यातु मृत्युर्मामारयादितिः अहितगुं रुदितं गीतं वीणापनवलासितं मृतं जीवं च यत्किञ्चितु अङ्गानि स्नेव विद्धिततु अतृस्यगतृस्य ध्यायतु अस्माज्जाता मे मिदूचरन्नु पुत्रो निरृत्या वै देहः अचेता यश्च चेतनः सतं मणिमविन्दतु सोऽनङ्गुलिरावयतु सोऽग्रीवः प्रत्यमुञ्चतु सोजिह्वो असश्चत नैतमृषिं विदित्वा नगरं प्रविशेतु यदि प्रविशेतु मिदौ चरित्वा प्रविशेतु तत्सम्भवस्य व्रतम् आतमग्नेरदन्तिष्ठ एका आस्वमेकयोजनम् एकचक्रमेकधुरं वादध्राजिगतिं विभो नरिष्यति नौ व्यधते नास्याक्षो यातु सज्जति यच्वेता आन् रोहिताग्श्चाग्नेः तदे युक्त्वा हरितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्ठये विगुंसत्या च दशभिश्च वहसे त्रिगुंसता च न यद्दिर्वाय विहता विमुञ्च आतनुष्व उद्धमाधमसन्धमाम् आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमान् इतः सिक्तगुं सूर्यगतं चन्द्रमसेरसङ्क्रुधीं वारादञ्जनयाग्रेऽग्निं य एको रुद्रमुच्यते असङ्ख्याताः सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधताम् आमन्त्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निये मुरिन्नपासिनः ददन्वेवता इहि मामन्त्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा केचिन्निये मुरिन्नपासिनः निदन्वेवताम् इमीम् अनुभिश्च महद्भिश्च निगृष्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुको अग्निर्विभ्राष्टिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणस्वस्य मेणे गौरावस्कन्दिन्नहल्यायै जारां कौशिकब्राह्मणगौतमब्रुवाणाम् अरुणास्वायिहागताः वसवपृथिवीक्षितः अष्टौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते। ताम्रास्वास्ताम्ररदाः ताम्रवर्णास्तदासिताः दण्डहस्ताक्कादग्धतः युतो रुद्राः पराङ्गताः उक्तग्रस्तानं प्रमाणं च पुरयितां बृहस्पतिश्च सविता च विश्वरूपैरिहागतां रदेनोदकवर्त्मनाम् अप्सुसा इति तद्वयोः उक्तो वेशो वासागुंसि च कालावयवानामृतप्रतीज्यां वासात्या इत्यस्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रोहिणो मीमागुंसां चक्रे तस्यैषा भवति वास्त्रेव विद्युतिति ब्रह्मण उदरणमसि ब्रह्मण उदीरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु अष्टयोन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु अष्टयोनीमष्टपुत्राम् अष्टपत्नीममोन्धिवम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु सोत्रमाणं महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देव अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परीं देवाम् उपप्रैः सप्तभिः परामार्ताण्डमास्यतु सप्तभिः पुत्रैरदितिः उपप्रयत्पूर्व्यं युगं प्रजायै मृत्यवे ततु परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वाग्श्चेत्येते हिरण्यगर्भो हगुंसः सुशिशतो ब्रह्मजिज्ञानं तदित्पदमिति गर्भप्राजापत्यः अधपुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामा पशूनां मम प्राणानादायोधगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामा पशूनां मम प्राणानादायास्तङ्गाः असौ य आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामा पशूनां मम प्राणैरापूरिष्ठाः असौ योपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामा पशूनां मम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसृपतमोऽसृपताम् इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसृपतमोऽसृपताम् इमऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसृपतमोऽसृपताम् अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसृपतमोऽसृपाम् मम प्राणैरपप्रसृपमोऽसृपाम् इदमहं सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसृपमोऽसृपाम् इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामा पशूनां मम प्राणैरपप्रसृपमोऽसृपाम् ॐ भूर्भुवः स्वः एतद्वो मिथुनं माणो मिथुनगुं रेढ्वम् अदादित्यस्याष्टपुरुषस्यां वसूनामादित्यानागस्थाने स्वदेशा भाणीम्। रुद्राणामादित्यानागुस्ताने स्वदेहसा भाणीम् आदित्यानामादित्यानागुस्ताने स्वदेहसा भाणीम् सतागुं सत्यानाम् आदित्यानागुस्ताने स्वदेहसा भाणीम् अभिदोन्वतामभिघ्नतां वातवतां मरुताम् आदित्यानागुस्ताने स्वदेहसा भाणीम् ऋभूणामादित्यानागुस्ताने स्वदेहसा भाणीम् विश्वेशान् देवानाम् आदित्यानागुस्ताने स्वदेहसा भाणीम् संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वदेहसा भाणीम् ॐ भूर्भुवः स्वः रस्मयो वो मिथुनं माणो मिथुनगुं रेढ्वम् आरोगस्य स्थाने स्वदेहसा भाणीम् भ्राजस्य स्थाने स्वदेहसा भाणीम् पर्रस्य स्थाने स्वदेहसा भाणीम् पतङ्गस्य स्थाने स्वदेहसा भाणीम् स्वर्णरस्य स्थाने स्वदेहसा भाणीम् ज्योतिषीमतस्य स्थाने स्वदेहसा भाणीम् विभासस्य स्थाने स्वदेहसा भाणीम् कश्यपस्य स्थाने स्वदेहसा भाणीम् ॐ भूर्भुवः स्वः आपो वो मिथुनं माणो मिथुनगुं रेढ्वम् अध वायोरेकादशपुरुषस्यैकादशस्त्रीकस्यां प्रभ्राजमानानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् विपदातानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् वासुकि वैद्युतानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् रजतानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् परुषाणागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् श्यामानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् कपिलानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् अतिलोहितानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् ऊर्ध्वानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् औपतन्तानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् वैद्युतानागुं रुद्राणागुस्थाने स्वदेहसा भाणीम् प्रव्राजमानीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् विपदातीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् वासुकि वैद्युतीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् रजतानागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् परुषाणागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् श्यामानागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् कपिलानागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् अतिलोहितीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् ऊर्ध्वानागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् अवपतन्तीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् वैद्युतीनागुं रुद्राणीनागुस्थाने स्वदेहसा भाणीम् ॐ भूर्भुवः स्वः रूपाणि वो मिथुनं माणो मिथुनगुं रेढ्वम् अदाग्नेरष्टपुरुषस्याम् अग्ने पूर्वदिश्यस्य स्थाने स्वदेहसा भाणीम् जातवेदस उपदिश्यस्य स्थाने स्वदेहसा भाणीम् सहोजशो दक्षिणदिश्यस्य स्थाने स्वदेहसा भाणीम् अजिराप्रोपदिश्यस्य स्थाने स्वदेहसा भाणीम् वैश्वानरस्यापरदिश्यस्य स्थाने स्वदेहसा भाणीम् नर्यापस उपदिश्यस्य स्थाने स्वदेहसा भाणीम् पङ्क्तिरादस उदग्दिश्यस्य स्थाने स्वदेहसा भाणीम् विसर्पिण उपदिश्यस्य स्थाने स्वदेहसा भाणीम् ॐ भूर्भुवः स्वः दिशो वो मिथुनं माणो मिथुनगुं रेढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः तस्मान्न परिपाहि दक्षिणापूर्वस्यां दिशि विसर्पी नरकः तस्मान्न परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्न परिपाहि उत्तरापरस्यां दिश्य विषादी नरकः तस्मान्न परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि च तक्रतवित्येते इन्द्रघोषावो वसुभिः पुरस्तादुपददताम् मनोजवसो वप्युत्तुभिर्दक्षिणत उपददताम् प्रचेतावो रुद्रैः पश्चादुपददताम् विश्वकर्मा व आदित्यैरुत्तरत उपददताम् त्वष्टावो रूपैरुपरिष्टादुपददताम् सञ्जानं वः पश्चादिति आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवीं चन्द्रमादिक्षु नक्षत्राणि स्वलोके एवाह्येवाह्यग्ने एवाहि वायो। ये वा हि इन्द्र ये वा हि पूषन् ये वा हि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह संशस्करद्धिया वायवस्वारस्मि पतयः मरीच्यात्मानो अद्रुहः देवेर्भुवनसुवरीः पुत्रवत्वाय मे सुतां महानाम्नेर्महामानाः महसो महसस्वः देवे पर्जन्यसुवरीः पुत्रवत्वाय मे सुताम् अपासुष्णिमपारक्षः अपास्नुष्णिमपारघम् अपा आघ्रामपचावर्त्यम् अपदेवीरितो हितां वज्रं देवीरजीतागुश्च भुवनं देवसुवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशतां भद्रं करिणेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु केतवो अरुणासश्च ऋषयो वातरसेनाः प्रतिष्ठागुंसतदाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशे योपां पुष्पं वेदां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेदाम् आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेदाम् आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुस्यतपत आयतनं वेदाम् आयतनवान् भवति आपो वा अमुस्यतपत आयतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदाम् आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेदाम् आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेदाम् आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति संवत्सरोपा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेदाम् आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेदां योऽप्सुनावं प्रतिष्ठितां वेदां प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेषाभ्यनूक्ताम् अपागुं रसमुदयगुं सन्नं सूर्ये शुक्रगुं समाभृतम् अपागुं रसस्य यो रसः त्वं वो गृह्णामित्युममिति इमे वै लोका अपागुं रसः ते मुस्मिन्नादित्ये समाभृताः जानुदग्निमुत्तरवेधें खात्वा अपां पूरयित्वा गुल्पदग्नम्। पुष्करपर्णैः पुष्करदण्डैः पुष्करैश्च सग्गस्तेर्यां तस्मिन् विहायसे अग्निं प्रणीयोपसमादाय ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सु ह्ययं चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमवितयेता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुष्विति एतद्दस्म वा आहुः सिण्डिलाः कमग्निञ्चिनुते सत्रियमग्निञ्चिन्वाणः संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नासिकेतमग्निञ्चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्र्यमग्निञ्चिन्वाणः ब्रह्मप्रत्यक्षेण कमग्निञ्चिनुते वैश्वसुजमग्निञ्चिन्वाणः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुवाक्यमासुमग्निञ्चिन्वाणः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वाण इति य एवासौ यतश्चामुतश्चाविदीपाति तमिति यो अग्नेर्मृतूया वेद मिथुनवान् भवति आपो वा अग्नेर्मृतूयाः मिथुनवान् भवति य एवं वेद आपो वा इदमासं सलिलमेव स प्रजापतिरेकपुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्तताम् इदगुं सृजेयमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनूक्तां कामस्तदग्रे समवर्तताधीं मनसो रेतप्रदमै यदासीत् सतो बन्धुमसति निरविन्दन् प्रतिप्रतीस्या कवयो मनीषेति उपैनन्तदुपनमति यत्कामो भवति य एवं वेदां सतपोतप्यतां सतपस्तप्त्वा शरीरमधूनुतां तस्य यन्मागुं समासीतु ततोरुणाकेतवो वातरशनश्रवदतिष्ठन् ये नखाः ते वैखानसाः ये वालाः ते वालकिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीतुं मम वैत्मग्मागुंसां समभूतुं नेत्यब्रवीतुं पूर्वमेवाहमिह समितिं तत्पुरुषस्य पुरुषत्वं सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातुं भूत्वोदतिष्ठतु तमब्रवीतुं त्वं वै पूर्वगुं समभूः त्वमिदं पूर्वः कुरुष्वेति सहित आदायापः अञ्जलिना पुरस्तादुपादधातु एवाह्येवेति तत आदित्यवुदतिष्ठतु सा प्राचीदिको अदारुणकेतुर्दक्षिणत उपादधातु एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणाधिको अदारुणकेतुः पश्चादुपादधातु एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीधिको अदारुणकेतुरुत्तरत उपादधातु एवाहीन्द्रेति ततो वा इन्द्रवुदतिष्ठतु सोतीं सोदीचीधिको अदारुणकेतुर्मध्य उपादधातु एवाहि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्धिको अदारुणकेतुरुपरिष्टादुपादधातु एवाहि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सरसश्चोदतिष्ठन्नो गन्धर्वाप्सरसश्चोदतिष्ठन्नो सोर्ध्वाधिको या विप्रुषो विपरापतन्नो ताभ्योऽसुरा रक्षागुंसि पिशाचाश्चोदतिष्ठन्नो तस्मात्ते पराभवन्नं विप्रुड्बोहिते समभवन्नं तदेषाभ्यनोक्ताम् आपो हयद्बृहतीर्गर्भमायन्नो दक्षं दधानाय नयन्ते स्वयम्भुं तत इमेऽद्य सृज्यन्त सर्गाः अद्यो वा इदगुं समभूः तस्मादिदगुं सर्वं ब्रह्म स्वयं विति तस्मादिदगुं सर्वगुं शिथिलमिवा ध्रुवमिवा भवतु। प्रजापतिर्वा वततु आत्मनात्मानं विधाय तदेवानुप्राविशतु तदेषाभ्यनूक्ता विधाय लोकान् विधाय भूतानि विधाय सर्वा प्रदिशो दिशश्च प्रजापतिप्रथमजारुतस्याम् आत्मनात्मानमपि संविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्यां तदेवानुप्रविशति य एवं वेद। चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युतो स्तनयुत्नुर्वृष्टिः तान्वेवावरुन्धे आतपति वर्ष्या गृह्णाति ता पुरस्तादुपदधाति एता वै ब्रह्मवच्चस्या आपः मुखत एव ब्रह्मवच्चसमवरुन्धे तस्मान्मुखतो ब्रह्मवच्चसितरः कोऽप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तेर्गृह्णाति ता उत्तरत उपदधाति ओजसा वा एता वहन्तीरिवोद्गतीरिव आकूजतीरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोद्दवोजस्वितरः सम्भार्या गृह्णाति तामद्य उपदधाति इयं वै सम्भार्याः अस्यामेव प्रतितिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपादधाति असौ वै पल्वल्याः अमुस्यामेव प्रतितिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वातरशनर्षयो शिन्वन् तस्मादारुणकेतुकः तदेषाभ्यनूक्ता केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतदाहि समाहितासो सहस्रदाय समितिं चतसश्चैव सहस्रशश्च प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेधाम् जानुदग्निमुत्तरवेधें खात्वा अपां पूरयति अपागुं सर्वत्वायां पुष्करपर्णगुं रुक्मं पुरुषमुत्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वा वा अस्ति यावदेततु यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेवमेधमवरुन्धे अदो स्वर्गस्य लोकस्य समस्त्यै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धिया इति वायवस्वारस्मि पतयः लोकं पृणच्यध्रं पृणां यास्तिस्रः परमजाः इन्द्रघोषावो वसुभिरेवाह्येवेति पञ्चदोपदधाति पञ्चशतय उपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं प्रणया द्वितीयामुपदधाति पञ्चपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजा पादः विराज्येव प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेद अग्निं प्रणीयोपसमाधायां तमभित एत अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुस्विति अतः स्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्नित्यनुषङ्गं मन्यामहे नाना वा एतेषां वीर्याणि कमग्निं चिनुते सत्रियमग्निं चिन्वानः कमग्निं चिनुते सावित्रमग्निं चिन्वानः कमग्निं चिनुते नासिकेतमग्निं चिन्वानः कमग्निं चिनुते चातुर्होत्र्यमग्निं चिन्वानः कमग्निं चिनुते वैश्वसुजमग्निं चिन्वानः कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वानः कमग्निं चिनुते। इममारुणकेतुकमग्निं चिन्वाण इति वृषा वा अग्निः वृषाणो सग्स्पालयेतु अन्येता आस्य यज्ञः तस्मान्नानुसज्यः सोत्तरवेदसुक्रतुचिन्वीताम् उत्तरवेद्यायज्ञश्चीयते प्रजाकामश्चिन्वीताम् प्राजापत्यो वा एषोऽग्निः प्राजापत्या प्रजाः प्रजावान् भवति एवं वेदां पशुकामश्चिन्वीतां संज्ञानं वा एतत्पशूनां यदापः पशूनामेव संज्ञानेऽग्निञ्चिनुते पशुमान् भवति एवं वेदां वृष्टिकामश्चिन्वीताम् आपो वै वृष्टिः पर्जन्यो वर्षको भवति एवं वेदाम् आमयावीचिन्वीताम् आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अभिसर्गश्चिन्वीतां वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरति शृणुत एनं तेजस्कामो यशस्कामः ब्रह्मवच्चसकामः स्वर्गकामश्चिन्वीताम् एतावद्वा वा अस्ति यावदेततु यावदेवास्ति तदवरुन्धे तस्यैतद्व्रतं वरुषति न दावेतु अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमोऽत्र पुरीषं कुर्यातु न निष्टीवेतु न विवसनस्नायातु गुह्यो वा एषोऽग्निः एतस्याग्नेरणतिदाहाय न पुष्करपर्णानि हिरण्यं वादितिष्ठेतु एतस्याग्नेरणभ्यारोहाय न कूर्मस्यास्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निञ्चिनुते य उचैनमेवं वेधाम् इमानुकं भुवनाशेषधेमाम् इन्द्रश्च विश्वेश देवाः यज्ञं च नस्त्वन्वं च प्रजां च आदित्यैरिन्दः सह शेषधातुम् आदित्यैरिन्दः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डीभवजमामुहुः सुखादेन्दुःखनिधनां प्रतिमुञ्चस्वस्वां पुरं मरीषयस्वायम्भुवाः ये शरीराण्यकल्पयन्नु ते ते देहं कल्पयन्तु मा च तेख्यास्मतीरिषतु उत्तिष्ठतमाः स्वप्ताम् अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तुप्तासः सूर्येण सयुजोषसः युवा सुवासाः अष्टाचक्राणवद्वारां देवानां पौरयोध्यां तस्यागुं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेदाम् अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुःकीर्तिं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मां विवेश पराजितां पराङ्गेत्यज्यामयीं पराङ्गेत्यनासिकीं यः चामुत्र चान्वेति विद्वान् देवासुरानुभयानुं यत्कुमारी मन्त्रयते यद्योषिद्यत्प्रतिव्रताम् अरिष्ठै यत्किञ्च क्रियते अग्निस्तदनुवेधति अश्रुतासश्रुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकता इव संयन्ति रश्मिभिः समुदीरिताः अस्मान् लोकादमुष्माच्च ऋषिभिरधात् पृश्निभिः अपेतवीतविषसर्पतातः एतस्तपुराणा ये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तं यमो दधात्तवसानमस्मै नृमणन्तु नृपात्वर्यः अकृष्टा ये च कृष्टजाः कुमारीषु कनीनीषु जारिणीषु शयेहिताः रेतपीता आण्डपीताः अङ्गारेषु शयेहुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजघान् शतमिन्नु शरदः अदो यद्ब्रह्म विलभं पितॄणां च यमस्य च वरुणस्याश्विनोरग्नेः मरुतां च विहायसां कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं। पुत्रानापो देवीरिहाहितां विशीर्ष्णीं रुद्रशीर्ष्णीं च अपेतो निरृतिगुंहतः परिबादग्स्वेदकुक्षं निजगगुं सबलोधरं सतान् वाच्यायया सह अग्नेनाशय सन्दृशः ईर्ष्यासूये भुवुक्षां मन्यं कृत्याञ्च धीधिरे रथेन किगुं सुखावताम् अग्नेनाशय सन्दृशः पर्जन्याय प्रघायतां दिवस्पुत्राय मीडुषे स नो यवसमिच्छतु इदं वश पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोतां मयो भूर्वातो विश्वकृष्णयः सन्त्वस्मे सुविप्पलावोषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्वतां पर्जन्यपुरुषीणां पुनर्मामयत्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितु मां पुनर्द्रविणमयितु मां यन्मेऽद्य रेतपृथिवीमस्काणुं यदोषधीरप्यसरद्यदापः इदं तत्पुनराददे दीर्घायुत्वाय वक्षसे यन्मे रेतः प्रसिच्यते यन्न आजायते पुनः तेन माममृतं कुरु तेन सुप्रयसं कुरु अद्यस्तिरोदा जायतां तव वैश्रवणः सदां तिरोदेहि सपत्नान्नः ये अपोस्न्यन्ति केचन त्वास्त्रीं मायां वै ईश्रवणः रथगुं सहस्रबन्धुरं पुरश्चक्रगुं सहस्रास्वम् आस्तायायाहि नो बलिं यस्मै भूतानि बलिमावहन्ति धनं गावो अस्ति हिरण्यमस्वानु असौ सुमतो यज्ञियस्यां श्रियं बिभ्रतोऽन्नमुखीं विराजं सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ सद्वाट्टारगमन्तां सगुंहार्यन्नगरन्तवाम् इति मन्त्राः कल्पोतवोर्ध्वं यदि बलिगुं हरे एतु हिरण्यनाभये विदधये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अद बलिगुं हृत्वोपतिष्ठेत क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयज्ञस्मः नमस्ते अस्तु मामाहिगुंसीः अस्मात् प्रविश्यान्नमद्धीति तमग्निमादधीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधाभूः तिरोधाभुवः तिरोधास्वः तिरोधाभोर्भुवस्वः सर्वेषां लोकानामाधिपत्येसीदेति तमग्निमन्धीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधाभो स्वाहा आं तिरोधाभुवः स्वाहा आं तिरोधास्वस्वाहा आं तिरोधाभोर्भुवस्व स्वाहा आं यस्मिन्नस्य काले सर्वा आहुतिर्होता भवेयुः अपि ब्राह्मणमुखीनाः तस्मिन्नह्रकाले प्रयुञ्जीतां परसुप्तजनाद्वेपि मा स्वप्रमाध्यन्तमाध्यापयेतु सर्वार्धा आसिध्यन्ते य एवं वेदां क्षुद्यन्यदमजानतां सर्वर्धा न सिध्यन्ते यस्ते विघातको भ्राता ममान्तर्हृदये स्थितः तस्मा इममग्रं पिण्डं जुहोति तस्मा इममग्रपिण्डं जुहोति तस्मा इममग्रपिण्डं जुहोमि समेऽर्धान्मा विवधीतुं मयि स्वाहा राजाधिराजाय प्रसह्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतदाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी संवत्सरमेतद्व्रतञ्चरेतु द्वौ वा मासौ नियमः समासेन। तस्मिन्नियमविशेषाः त्रिसवणमुदकोपस्पर्शे चतुर्दकालपानभक्षस्यातु अहरहर्वाभैक्षमस्नीयात् औदुम्बरीभिसमिग्धिरग्निं परिचरेतु पुनर्मामयत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिरद्भिक्कार्यं कुर्वीत असञ्चयवान् अग्नये वायवे सूर्यायां ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सरायां वरुणायारुणायेति व्रतहोमाः प्रवर्ग्यवदादेशः अरुणाख आण्डर्षयः अरण्ये धीरन्नं भद्रं करिणे वृदित्वे च पित्वा महानाम्नि सर्गस्पर्शां तमाच आर्यो दध्यातुं शिवानस्यन्तमेत्योषधीरा लभते सुमृढीकेति भूमिम् एवमपवर्घ्ये धेनुर्दक्षिणां कगुं संवादक्षक्षौमम् अन्यद्वा शुक्लं यदा शक्तिवाम् एवग्स्वाध्याय धर्मेण अरण्ये धीयीताम् तपस्वी पुण्यो भवति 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 तपस्वी पुण्यो भवति। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः।